नमस्कारः ई स्नातकोत्तर पाठ्यक्रमस्य अस्याम् ई पाठशालायां भवतां समेषां सुधीजनानां हार्दं स्वागतम् अहं करोमि। अद्यतनीय कक्षायां यः खलु पाठः निर्धारितः वर्तते यस्य पाठस्य चर्चां वयं करिष्यामः तस्य विवरणम् इदानीं मया प्रस्तूयते। तत्र विषयनाम ज्योतिषगणितम्। अस्य ज्योतिषगणितस्य षष्ठमपत्रस्य सूर्यसिद्धान्त उत्तरार्धः इत्यस्य एकोनविंशतमोऽयं पाठः अद्य वर्तते ग्रहयुद्धम् इति नामकम्। भूमित्राणि, वयं सर्वे जानीमः यत् कस्यापि पाठस्य रचनामूले किमपि उद्देश्यं तु भवत्येव। तस्य पाठस्य अध्ययनेन को लाभः भविष्यति, किमर्थं पाठस्यास्य अध्ययनम् अस्माभिः कर्तव्यम् इत्येतदर्थं पाठाध्ययनस्य यानि उद्देश्यानि सन्ति तेषाम् उद्देश्यानां ज्ञानं तु तान्युद्देश्यानि मया इदानीं भवतां पुरतः उपस्थाप्यन्ते। तत्र सर्वप्रथमम् अस्य पाठस्य अध्ययनेन छात्राः पञ्चताराग्रहाणां विषये ज्ञानं प्राप्स्यन्ति। तत्र पञ्चताराग्रहाणां विषये ज्ञानं नाम के सन्ति पञ्चताराग्रहाः, तत्र भौम, बुध, गुरु, शुक्र, शनयः, एते पञ्चैव पञ्चताराग्रहाः सन्ति स्व आकार अनुरोधेन। अतः एतेषां पञ्चताराणां विषये छात्राः ज्ञानं प्राप्स्यन्ति अस्य पाठस्य अध्ययनेन। एवमेव ग्रहयुतिप्रसङ्गे ग्रहयुतौ युद्धसमागमास्तभेदज्ञाने अपि छात्राः कुशलाः भविष्यन्ति। अर्थात् ग्रहयुति अवसरे युद्धं कथं भवति, कश्च भवति समागमः, अस्तमनभेदज्ञानमपि कथं भवितुं शक्यते इत्येतस्मिन् विषयेपि छात्राः प्रवीणाः भविष्यन्ति। तथा च यदा ग्रहयुद्धं जायते तदा ग्रहयुद्धावसरे पराजितस्य जैनश्च लक्षणे छात्राः दक्षाः भविष्यन्ति। अर्थात् यदा द्वयोः ग्रहयोः मध्ये युद्धं जायते तदा कः ग्रहः पराजितः, कश्च ग्रहः विजयी भवति, तस्य कानि लक्षणानि सन्ति, कथम् अत्र निर्धारणं कर्तव्यं यत् कः ग्रहः विजयी वर्तते, कश्च ग्रहः पराजितः वर्तते, तत्र लक्षणविषये छात्राः अस्य पाठस्य अध्ययनेन पटवः भविष्यन्ति। एवमेव ग्रहयुद्धे शुक्रस्य वैशिष्ट्यमपि ज्ञास्यन्ति। अर्थात् ग्रहयुद्धं तु भवति ग्रहयोः मध्ये, तत्र कावपि द्वौ ग्रहौ युद्धस्थौ भवितुं शक्येते। अतः तत्र तेषां पञ्चताराग्रहाणां मध्ये शुक्रस्य किं वैशिष्ट्यं वर्तते ग्रहयुद्धावसरे, तत्र का विशेषता अस्माकं ग्रन्थेषु प्रतिपादिता वर्तते शुक्रविषये, तस्याः विशेषतायाः ज्ञानमपि सरलतया अस्य पाठस्य अध्ययनेन छात्रेभ्यः भविष्यति। एवमेव ग्रहयुद्धग्रहयुतिजन्यफलज्ञानेऽपि छात्राः प्रवीणाः समर्थाः पटवः भविष्यन्ति। अर्थात् यदा आकाशे द्वयोः ग्रहयोः युद्धं जायते वा युतिः जायते तदा ज्योतिषशास्त्रं स्कन्धत्रयात्मकं वर्तते। सिद्धान्तस्कन्धानुरोधेन युतेः ज्ञानं, समागमस्य ज्ञानं, युद्धस्य वा ज्ञानं जायते तदा प्रभावशास्त्रानुरोधेन तत्र किं फलं भविष्यति अस्याः युतेः समागमस्य वा इत्येतस्मिन् विषयेपि अस्य पाठस्य अध्ययनेन छात्राः समर्थाः प्रवीणाः वा भविष्यन्ति। भूमित्राणि, वयं सर्वे जानीमः यत् ऊर्ध्वाधः संस्थया गगने स्थितानां समेषामपि गगनेचराणां संयोगस्तु असम्भाव्यमेव वर्तते, यतोहि एते ग्रहाः स्वकीयविमण्डलवृत्तेषु परस्परम् अधिकतर अन्तरेण अन्तरिताः गगने परिभ्रमन्ति, अतः तेषां बिम्बानां संयोगस्तु असम्भव एव। कदापि तेषां बिम्बानां युतिः वस्तुतः वास्तविकरूपेण न भवितुं शक्यते, यतोहि युत्यनुरोधेन तत्र विस्फोटः भविष्यति परन्तु एवं न दृश्यते, यतोहि तत्र तेषां ग्रहाणां कक्षामध्ये ऊर्ध्वाधः अन्तरं वर्तते। अर्थात् ऊर्ध्वोर्ध्वक्रमेण सर्वेपि ग्रहाः स्वकीयकक्षायां स्वकीयविमण्डलवृत्ते भ्रमन्ति, अतः कक्षाभेदत्वात् तत्र वास्तविकयुतिः तु न जायते, परन्तु एवं प्रतीयते यत् आकाशे तयोः ग्रहयोः युतिः जाता यदा वयम् आकाशे पश्यामः।
परम च अवलोकनीय अंशोयम वर्तते यत् दूरतरे दृश्यगोले यदा द्वयोः ग्रहयोः याम्युत्तरांतरम् अत्यल्पं भवेत् तदा अस्माभिः भूस्थितजनैः ग्रहौ एकत्रैव गतावेव दृश्येते किंच तस्य ग्रहयोगदर्शनस्य शुभाशुभफलमपि लोकानामुपरि पतत्येव प्रभावशास्त्रानुरोधेन अस्य ज्ञानम् अस्माभिः कर्तुं शक्यते एतस्मादेव युतिजन्य शुभ अशुभफलज्ञानार्थं किंवा ग्रहयुद्धजनितफलज्ञानार्थं सूर्यांशपुरुषेणापि इत्थं भणितं स्वकीयग्रन्थे यत् भावाभावाय लोकानां कल्पनेयं प्रदर्शिता स्वमार्गगाः प्रयान्त्येते दूरम् अन्योन्यमाश्रिताः अर्थात् ग्रहयुतिजन्य शुभाशुभफलं संहिताग्रन्थेषु प्रायः सर्वत्रापि विस्तरेण लभ्यते एव तत्र युतिर्नाम कयोश्चिद्वयोः ग्रहयोः खगोलीयपिण्डयोः परस्परान्तराभावः अर्थात् यदा तयोः द्वयोः मध्ये परस्परान्तराभावप्रतीतिः अस्माभिः जायते तदा तयोः द्वयोः ग्रहयोः आकाशे युतिः भवति अतः यदा द्वयोः ग्रहयोः अन्तराभावः सम्भवेत् तदा उभावपि ग्रहौ राश्यादिप्रमाणेन सर्वावयवेन तुल्यौ भवतः तेन तुल्यपरिमाणकानां कुजादीनां ताराग्रहाणाम् अन्योन्यसंयोगेन कदाचित् युद्धं कदाचिच्च समागमः भवत्येव ग्रहाणां बिम्बसापेक्षत्वादेव युद्धसमागमादिलक्षणानि प्रथितानि सन्ति अतः लघुपरिमाणकानां भौमादीनां पञ्च ताराग्रहाणां महता ग्रहेण चन्द्रेण संयोगः समागम एव कथितः इति युक्तियुक्तमेव प्रतिभाति यतोहि चन्द्रबिम्बस्य मानं तु अत्यधिकं भवति पञ्चताराग्रहापेक्षया उक्तमपि वर्तते ग्रहयुतौ युद्धसमागमादिलक्षणत्वेन सूर्यसिद्धान्ते यत् ताराग्रहाणामन्योन्यं स्यातां युद्धसमागमौ समागमः शशाङ्केन सूर्येणास्तमनं सह इदानीं प्रश्नोऽयं समुत्पद्यते यत् अत्र युद्धस्य कारणं किं वर्तते किमर्थं युद्धं जायते तथा च युद्धस्य कति भेदाः सन्ति किं च युद्धस्य फलमिति प्रश्ने सत्युच्यते यत् युतिकाले सर्वावयवेन तुल्ययोः ग्रहयोः क्रान्तिवृत्ते एकमेव स्थानम् अतः तदा एवंविधस्थित्यां तयोः द्वयोः ग्रहयोः शरौ अपि नाम विक्षेपौ अपि एककदम्बप्रोतवृत्तगतौ भवतः अतः शरयोः एकदिक्त्वे तु अन्तरेण भिन्नदिक्त्वे च शरयोः योगेन विक्षेपयोः योगेन तयोः ग्रहयोः दक्षिणोत्तरान्तरं भवतीति स्पष्टमेव वर्तते अर्थात् यदि युतिकालिकग्रहयोः शरमानम् एकदिशि एव वर्तते यदि द्वयोरपि ग्रहयोः शर उत्तरदिशि वर्तते दक्षिणदिशि वा वर्तते तर्हि तयोः अन्तरेण तथा च यदि दिग्भिन्नं तत्र वर्तते नाम एकग्रहः क्रान्तिवृत्ताद् उत्तरस्थः अपरश्च दक्षिणस्थः वर्तते तर्हि भिन्नदिक्त्वे तयोः द्वयोः शरयोः योगेन ग्रहयोः स्पष्टदक्षिणोत्तरान्तरं लभ्यते किं च यदा एतद्दक्षिणोत्तरान्तरं परमाल्पं स्यात् तदा पूर्वापरान्तराभावे ग्रहयोः युतिः भवति अर्थात् यदा दक्षिणोत्तरान्तरं न्यूनं भवति तथा च पूर्वापरान्तरं तु गत्यनुरोधेन अभावः भवत्येव तदा एवंविधस्थित्यां ग्रहयोः युतिः जायते परञ्च ग्रहयोः दक्षिणोत्तरान्तरं परमाल्पं कदम्बसूत्रे एव भवति इति भास्कराचार्येणापि भणितं स्वकीयग्रन्थे यत् युतिः नाम यदा आकाशे द्वयोरत्यल्पमन्तरं तत्प्रायः कदम्बस्थसूत्रेरेव भवति वराहमिहिराचार्येणापि बृहत्संहितायां युद्धाध्याये युद्धस्य कारणं तस्य भेदाश्च एवमेव फलमपि उक्तं यथा वियतिचरतां ग्रहाणाम् उपर्युपर्यात्ममार्गसंस्थानम् अतिदूराद्दृग्विषये समतामिव सम्प्रयातानाम् आसन्नक्रमयोगाद् भेदोल्लेखांशुमर्दनासव्यैः युद्धं चतुष्प्रकारं पराशराद्यैर्मुनिभिरुक्तम् अर्थात् पराशरादिमुनिभिः चतुष्प्रकारकं युद्धं स्वकीयग्रन्थेषु वर्णितम्
अत्र वराहमिहिराचार्येण चतुर्णामेव युद्धानाम् उल्लेखः कृतः बृहत्संहितायां, परन्तु सूर्यसिद्धान्ते तथा न वर्तते। अतः अग्रे सर्वमपि तत्र युद्धभेदविषये चर्चां वयं करिष्यामः। तत्र सर्वप्रथमं युद्धचर्चातः प्राक् अस्य ज्ञानम् आवश्यकं वर्तते यत् समागमः पदेन किं जायते। तत्र भौमादि पञ्चताराग्रहाणाम् अन्योन्यं चन्द्रेण सह युतौ एव समागमः जायते। एवमेव युतिशब्दस्य ज्ञानमपि आवश्यकं वर्तते। इदं तु शब्देनैव ज्ञायते यत् यदा द्वयोः कयोश्चित् ग्रहयोः परस्परान्तराभावः स्यात् तदा तौ द्वौ ग्रहौ सर्वावयवेन समौ भवितां, तथा च एतादृशी स्थितिरेव युतिसंज्ञिका भवति। एवमेव ग्रहयुद्धावसरे एकः ग्रहः पराजितः भवति, अपरश्च विजयी भवति। तर्हि पराजयपदेन को अर्थः ग्रहीतव्यः? वस्तुतः यथार्थरूपेण युद्धं तु तत्र न भवति ग्रहयोर्मध्ये। अतः कदा ग्रहः पराजितः जायते, तत्र किं लक्षणं वर्तते तस्य? तत्र यदा ग्रहः रश्मिहीनः, मलिनः, अस्फुटाकृतियुतः वा दक्षिणदिग्गतः भवति, तदा उत्तरस्थेन ग्रहेण सह असौ ग्रहः पराजितः भवति। तथा च कः ग्रहः विजयी भवति? याम्यदिग्गतो यो ग्रहो दीप्तिमान्, अर्थात् उत्तरदिग्गतः यः ग्रहः दीप्तिमान् भवति, विपुलबिम्बाकारकश्च भवति, असौ ग्रहः जयी भवति इति ज्ञेयः अस्माभिः। इदानीम् अनेन वृत्तचित्रमाध्यमेन ग्रहयुद्धस्य ये भेदाः प्राप्यन्ते अस्माकं शास्त्रे, तेषां प्रदर्शनं क्रियते। तत्र ग्रहयुद्धस्य भेदाः सन्ति एते, तत्र सर्वप्रथमम् उल्लेखः, तदनन्तरं भेदः, एवमेव अंशुविमर्दाख्यम् अपसव्याख्यं च युद्धं भवति, एवमेव समागमः भवति, कूटसंज्ञकयुद्धं तथा च विग्रहसंज्ञकयुद्धमपि अस्माकं ग्रन्थे वर्णितं वर्तते। इदानीं युतौ युद्धसमागमादिलक्षणानि कानि सन्ति तानि मूलश्लोकेन अत्र पञ्चताराग्रहाणां विषये वर्णितमस्ति यत् उल्लेखं तारकास्पर्शात् भेदे भेदः प्रकीर्त्यते, युद्धमंशुविमर्दाख्यम् अंशुयोगे परस्परम्। अंशादूनेपसव्याख्यं युद्धमेकोऽत्र चेदणुः, समागमो अंशादधिके भवतश्चेद् बलान्वितौ। अत्र भौमादीनां पञ्चताराग्रहाणां युतिकालानन्तरं तेषामेव परस्परं युद्धसमागमास्तादिनिर्धारणं कृतं वर्तते। तत्र सरलार्थे रूपेण वयं वक्तुं शक्नुमः यत् तारकास्पर्शात् अर्थात् भौमादयः पञ्चताराग्रहाः पूर्वमेव कथिताः, तेषु कयोश्चिद्वयोः परस्परं स्पर्शात् उल्लेखं नाम उल्लेखनामकं युद्धं भवति। यदा द्वयोः ग्रहयोः परस्परस्पर्शमात्रं जायते तदा एवं विधं युद्धम् उल्लेखनामकं युद्धं भवति। एवमेव भेदे अर्थात् भेदे द्वयोः तारकयोः भेदे सति भेदः प्रकीर्त्यते। अंशुयोगे परस्परं, द्वयोः तारकयोः परस्परम् अंशुयोगे अर्थात् किरणसंयोगे अंशविमर्दाख्यं, तया शरान्तरे माणिक्यार्धाधिकेऽपि परस्परं तयोः रश्मीनां सम्मेलनं यदा भवति तदा अंशुविमर्दाख्यं युद्धं प्रकीर्त्यते। अंशादूने अर्थात् द्वयोः ग्रहयोः परस्परमन्तरम् एकस्मादंशादपि ऊनं यदि भवति, यदि अल्पं भवति तथा च एकोऽत्र चेद् अणुः, किं वा अत्र एकः ग्रहः अणुः नाम लघुबिम्बात्मकः भवति, तस्य बिम्बमानं लघु यदि भवति तर्हि अपसव्याख्यं नामकं युद्धं भवति। यदि एवंविधस्थित्या भवति तदा तु अपसव्याख्यं नामकं युद्धं जायते। अंशादधिकेः अर्थात् द्वयोः ग्रहयोः दक्षिणोत्तरान्तरं शरान्तरं यदि षष्टिकलाभ्यः अधिकं भवति तदा द्वावपि बलान्वितौ, तथा च द्वावपि ग्रहौ यदि महद्बिम्बाकारकौ भवतः महद्बिम्बौ भवतः तदा समागमनामकयुद्धं जायते। एवं प्रकारेण वयं वक्तुं शक्नुमः यत् भौमादयः पञ्चताराग्रहाः लघुबिम्बत्वात् तारकाः उच्यन्ते, अतः एतेषां भौमादिपञ्चताराग्रहाणां मध्ये कयोश्चिद्वयोः अन्योन्यं स्पर्शात् उल्लेखनामकं युद्धं भवति। तत्रापि युतिकाले यदि द्वयोः ग्रहयोः शरान्तरं नाम याम्योत्तरान्तरं मानैक्यखण्डतुल्यं भवति, तयोः द्वयोः माने भवतः
मानैक्य खंडतुल्यम यदि शरांतरम भवति तदा तयोः बिंबनेम्योः स्पर्शमात्रमेव जायते एवं विधिस्थितौ उल्लेख संज्ञम युद्धम वदन्ति युतिभेदज्ञाः विद्वांसः। तथा च द्वयोः ग्रहयोः मानैक्यार्थात् ऊने शरांतरे एकस्य नेम्यामस्य अन्यस्य बिंबेन ग्रहणवद् भिद्यते, अर्थात् युद्धावान्तरभेद युद्धभेद तत्वज्ञैः उच्यते। किंच द्वयोरपि ग्रहयोः परस्परं किरणानां संयोगेन, अर्थात् यदा द्वयोः ग्रहयोः शरांतरे मानैक्यार्धाधिकेपि शरांतरे तयोः रश्मीनां सम्मेलनं यदा भवति तदा अंशुविमर्दाख्यं युद्धं प्रकीर्त्यते। अंशुनाम किरणम्, अतः किरणविमर्दाख्यम्, अंशुनां मध्ये किरणानां मध्ये तत्र युद्धं जायते, अतः अंशुविमर्दाख्यं युद्धमिदं भवति। पुनः द्वयोः तयोः ग्रहयोः याम्युत्तर अन्तरांशे शरांतरे एकस्मादंशात् अर्थात् षष्टिकलाभ्यः न्यूने सति अपसव्याख्यं युद्धं भवति। परं च तत्रापि मानैक्यार्धाधिके च यदि एको ग्रहः लघुबिम्बाकारकः भवेत् तदा भेदोऽयं भवति। इतः पूर्वं युद्धस्य भेदाः कल्पिताः, इदानीं समागम उच्यते। एवं प्रकारेण यदा द्वयोः ग्रहयोः शरांतरं षष्टिकलाभ्यः अधिकं भवति तदा उभावपि बलान्वितौ द्वौ ग्रहौ भवतः तथा च समागमनामकं युद्धं तदा जायते। इदानीं यदा ग्रहयोः मध्ये युद्धं जायते तदा एकः पराजितः भवति अपरश्च विजयी भवति। तत्र कानि लक्षणानि सन्ति पराजयस्य, विजयस्य च कानि लक्षणानि सन्ति इत्येतस्मिन् विषये ग्रहयुद्धे पराजितस्य जयिनश्च लक्षणानि श्लोकेस्मिन् वर्णितानि सन्ति। यथा अपसव्ये जितो युद्धे पिहितो अणुरदीप्तिमान् रुक्षो विवरणो विध्वस्तो विजितो दक्षिणाश्रितः उदक्स्थो दीप्तिमान् स्थूलो जयी याम्येऽपि यो बलि। अर्थात् तत्र आदौ युद्धे पराजितस्य ग्रहस्य लक्षणमिदानीम् उच्यते। पूर्वमपि उक्तं यत् अपसव्याख्ये युद्धे एकः ग्रहः लघुबिम्बात्मकः भवति। अपसव्याख्ययुद्धं तु तदा सम्भाव्यते यदा द्वयोः ग्रहयोः याम्युत्तरान्तरम् एकस्मादपि अंशाद् न्यूनं स्यात्, याम्युत्तरान्तरं रूपाल्पं यदा स्यात् तदा युद्धमिदं सम्भाव्यते। अतः अपसव्याख्येऽस्मिन् युद्धे यदा अणुबिम्बः ग्रहः महद्बिम्बग्रहरश्मिभिः आच्छादितो भवेत्, अर्थात् रश्मिहीनः यदा स्यात् तदा महद्बिम्बग्रहेण असौ ग्रहः पराजितः भवति। किं च यो ग्रहः प्रभारहितः अर्थात् निष्प्रभः यो ग्रहः जायते, रुक्षः नाम अस्निग्धः जायते, तत्र स्निग्धतायाः अभावः यस्य बिम्बे जायते, एवमेव विवर्णः अर्थात् स्वकीयवर्णेन स्वाभाविक यः वर्णः वर्तते ग्रहबिम्बस्य तेन वर्णेन यदि रहितः जायते नाम मलिनः जायते, तत्र स्फुटत्वं यदि न दृश्यते, अस्फुटाकृतिकः यदा ग्रहः जायते तस्य आकृतेः स्फुटतया दर्शनं न जायते तदा, तथा च यदि दक्षिणदिग्गतः ग्रहः भवति तदा उत्तरस्थेन विपरीतग्रहेण दीप्तिमता स्फुटबिम्बेन उपर्युक्तग्रहः पराजितः भवति। एवमेव उक्तम् आचार्यवराहमिहिरेणापि अस्मिन् सन्दर्भे यत् दक्षिणदिक्स्थः पुरुषः वेपथुरप्राप्य सन्निवृत्तोऽणुः अधिरूढो विकृतो निष्प्रभो विवर्णश्च यः स जितः। इदानीं युद्धे जैनः ग्रहस्य विषयेऽपि उच्यते तत्र कानि लक्षणानि जैनः ग्रहस्य वर्तते। तत्र यः ग्रहः प्रस्फुरणांशुमान उत्तरदिशः विपुलबिम्बश्च भवति स जयी भवति। अर्थात् सामान्यरूपेण तु वयं वक्तुं शक्नुमः यत् पराजयस्य यानि लक्षणानि सन्ति तेभ्यः लक्षणेभ्यः विपरीतानि यानि लक्षणानि सन्ति, अर्थात् प्रस्फुरणांशुमान् भवेत् ग्रहः, उत्तरदिक्स्थः भवेत्, तथा च बिम्बमानमपि विपुलं भवेत्। विपुलबिम्बाकारकः यदा ग्रहबिम्बः दृश्यते तदा असौ ग्रहः जयी भवति। अत्र न केवलं दक्षिणोत्तरदिग्गतोः ग्रहः क्रमेण जितो जयी च भवति, अर्थात् याम्यदिग्गतोऽपि यो ग्रहः दीप्तमान् विपुलबिम्बाकारश्च वर्तते सोऽपि जयी ज्ञेयः, अर्थात् तस्यापि विजयः जायते। किं वा उत्तरस्थोऽपि यदि ग्रहः अणुबिम्बाकारकः विरश्मिश्च यदि भवेत् तदा सः पराजितः एव ज्ञेयः अस्माभिः। सन्दर्भेऽस्मिन् वराहमिहिराचार्याणां मतं वर्तते यत् उक्तविपरीतलक्ष्यसम्पन्नो जयगतो विनिर्देश्यः
विपुलः स्निग्धो द्युतिमान् दक्षिणदिक्स्थोऽपि जययुक्तः। अत्र अवान्तरभेदोऽपि प्राप्यते विषयेऽस्मिन्। तत्र ग्रहयुद्धे अन्यदपि यद्वैशिष्ट्यं वर्तते तदिदानीं वच्मि। आसन्नावाप्युभौ दीप्तौ भवतश्चेत् समागमः स्वल्पौ द्वावपि विध्वस्तौ भवेतां कूटविग्रहौ। उभौ नाम युद्धलक्षणसङ्गतौ युद्धरतौ उभौ अपि ग्रहौ आसन्नौ अर्थात् राश्यादि अवयवैः सन्निकटौ यदा भवतः दीप्तौ अर्थात् विपुलरश्मियुतौ प्रदीप्तौ महद्बिम्बौ यदा आसन्नौ भवतः तदा कूटसंज्ञकं युद्धं जायते। पुनश्च यदि उभावपि ग्रहौ अस्फुटौ आसन्नौ च भवतः अर्थात् अस्फुटाकारकौ भवतः आसन्नौ च भवतः तदा विग्रहसंज्ञकं युद्धमुच्यते। इदमेव अन्तरं वर्तते कूटसंज्ञकविग्रहसंज्ञकयुद्धयोः मध्ये। वस्तुतः यदा युद्धलक्षणसङ्गतौ द्वावपि ग्रहौ परस्परम् आसन्नगतौ भूत्वापि विपुलकान्तियुक्तौ यदा स्यातां द्वावपि ग्रहौ यदि विपुलकान्तियुक्तौ भवतः तदा समागमलक्षणं ज्ञेयं। तस्य समागमस्य फलमपि जनानां पारस्परिकसमागमवत् प्रीतिकरमेव भवति अर्थात् जनेभ्यः प्रीतिकारकं समागमः भवति। किं च यदि उभावपि ग्रहबिम्बौ स्वल्पौ भूत्वा परस्पर आसन्नौ भवतः तदा क्रमेण तयोः कूटविग्रहौ इति ग्रहभेदौ भवेताम् युद्धभेदौ भवेताम्। तत्रापि यदि उभौ अपि स्वल्पासन्नौ च भवतः तदा कूटसंज्ञं युद्धं भवति। किं च द्वयोः विध्वस्तासन्नत्वेऽपि विग्रहाख्यं युद्धं भवति। एतयोः फलमपि जनानां कूटनीतिर्विग्रहः च यथासम्भवतः तथैव ज्ञेये अर्थात् नाम्नैव ज्ञायते कूटसंज्ञकयुद्धं विग्रहसंज्ञकयुद्धमपि। अतः यदा कूटसंज्ञकयुद्धं विग्रहसंज्ञकयुद्धं वा जायते तदा जनेष्वपि कूटनीतेः प्रभावः अधिकः दृश्यते तथा च विग्रहः अपि भवति। एवं प्रकारेण नाम्नैव एतयोः फलमपि ज्ञेयम्। तथा च जितविजेतृग्रहदिग्वासीनां ग्रहानुसारेण पराजयः जयश्च क्रमशः वक्तव्यः। वराहमिहिराचार्येणापि उक्तं यत् युद्धं समागमो वा यद्यव्यक्तौ स्वलक्षणैर्भवतः भुवि भूभृतामपि तथा फलमव्यक्तं विनिर्देश्यम्। अत्र विशेषः किं वर्तते इदानीं शुक्रस्य वैशिष्ट्यं यद्वर्तते ग्रहयुद्धावसरे तदुच्यते। उदक्स्थो दक्षिणस्थो वा भार्गवः प्रायशो जयी शशाङ्किनैवमेतेषां कुर्यात् संयोगसाधनम्। अर्थात् अस्य श्लोकस्य अर्थं वर्तते यत् अन्येषां चतुर्णामन्यतरेण सह युद्धे भार्गवः नाम शुक्रः विपुलबिम्बवतः उदक्स्थः दक्षिणस्थः वा भवेत् सः अधिकतरं जयी एव भवति। अर्थात् अस्माभिः पूर्वमेव लक्षणेषु उक्तं यत् यः ग्रहः दक्षिणदिग्गतः भवति सः पराजितः भवति, यः उत्तरदिग्गतः भवति सः विजयी भवति। परन्तु शुक्रस्य विषये वैशिष्ट्यमिदं वर्तते यत् विपुलबिम्बाकारकत्वात् शुक्रः दक्षिणदिक्स्थः भवेत् वा या उत्तरदिक्स्थः भवेत् स अधिकतरजयी एव भवति। अथ च कदाचित् लघुबिम्बः स च शुक्रः महद्बिम्बेन गुरुणा बुधेन वा पराजितोऽपि भवितुमर्हति। एवं न वर्तते यत् सर्वदैव शुक्रस्य विजय एव स्यात्। यदा लघुबिम्बाकारकः जायते शुक्रः कक्षायां भ्रमणवशात् तथा च गुरुणा बुधेन वा सः पराजितोऽपि भवितुं शक्यते। एतस्मादेव अत्र आचार्येण प्रायशः शब्दस्य प्रयोगः शुक्रस्य कृते कृतः। एवं प्रकारेण एतेषां भौमादिपञ्चताराग्रहाणां चन्द्रेण साकं यदा संयोगः जायते तदा समागमाख्यः उक्तः तथा च तस्य साधनमपि यथा सूर्यचन्द्रयोगसंसाधनं क्रियते तथैव अस्माभिः कर्तव्यं। यः साधनविधिः तुल्य एव वर्तते। भौमादिकयोः द्वयोः युतौ अपि एकम् अधस्थं चन्द्रम् अन्यम् ऊर्ध्वस्थायिनं प्रकल्प्य लम्बनावनति साधितुं शक्येते। लम्बनस्य नतेश्च साधनम् अस्माभिः कर्तुं शक्यते। सर्वेषामपि ग्रहाणां युतिजन्य शुभाशुभफलविषये पराशरस्याभिमतं वर्तते यद् ग्रहस्य ये यस्य हताः सवदेशाः पीडां संमृच्छन्ति स एव तस्य सम्प्राप्तवीर्यस्य जये समर्थाः भवन्ति तस्यार्धिचतुष्पदाढ्याः। अतः सारांशरूपेण अस्य पाठस्य वयं वक्तुं शक्नुमः यत् भौमादयः पञ्चताराग्रहाः लघुबिम्बत्वात् तारा इव दृश्यन्ते तथा च
तारक आकारत्वादेव एतेषां संज्ञा ताराग्रह इति जाता, अस्माकं शास्त्रे ग्रह ग्रंथकारैः कृता। एवमेव भौमादय ग्रहाणां परस्परं संयोगवशात् पञ्चधाः युद्धभेदाः अस्माकं सूर्यसिद्धान्ते वर्णितास्सन्ति। युतिकाले यदा द्वयोः शरान्तरं मानैक्यखण्डतुल्यं भवति तदा तयोः बिम्बयोः स्पर्शमात्रादेव तत्र उल्लेखसंज्ञकं युद्धं भवति। तथा च अपरे भेदे यदा ग्रहयोः मानैक्यार्थादपि अल्पं शरमानं भवति तदा एकस्य बिम्बम् अन्यस्य बिम्बेन ग्रहणवद्भिद्यते, तदा भेदाख्ययुद्धं भवति। तथा च तदनन्तरं द्वयोः ग्रहयोः अंशुयोगः यदा जायते तदा किरणयोगवशात् किरणयुद्धवत् अंशुविमर्दाख्यं युद्धं भवति। यदा द्वयोः ग्रहयोः शरान्तरे एकस्मादंशात् ऊने एकः ग्रहः लघुबिम्बकः भवेत् तदा अत्र अपसव्याख्यं युद्धं भवति। युद्धलक्षणसङ्गतौ उभावपि ग्रहौ यदि एकांशान्तर्गतौ एव यदि विपुलरश्मियुतौ भवतः, अर्थात् एकांशान्तर्गतौ अपि भवतः तथा च विपुलरश्मियुतौ अपि भवतः, तदा तयोः समागमः जायते। यदा च युद्धकाले ग्रहः रश्मिहीनः किं च महद्बिम्बग्रहरश्मिभिः आच्छादितः भवेत् तदा महद्बिम्बग्रहेण असौ लघुबिम्बकारकः ग्रहः पराजितः जायते। यः ग्रहः प्रस्फुरणांशुमान् उत्तरदिग्गतः विपुलबिम्बयुक्तश्च भवति स युद्धे जयिज्ञेयः, तस्य बिम्बः सम्यक्तया प्रतीयते, दर्शनं जायते आकाशे, प्रस्फुरणांशुमान् भवति एवंविधः, तथा च उत्तरदिक्स्थः भवति। एवं प्रकारेण असौ ग्रहः युद्धे विजयी भवति। तथा च एतद् ग्रहयुतिजन्य शुभाशुभफलमपि स्वस्वनामानुसारेणैव भूस्थितजनैः अनुभूयते। भूस्थितजनेषु अस्य प्रभावः जायते, किं वा सर्वत्रापि संहिताग्रन्थेषु एतस्य फलकथनप्रकारः विभिन्नपाठेषु उक्त एव वर्तते इत्येवमुक्त्वा एव विरमामि। धन्यवादः।